ऐसे तुम शयन खंड में मन से नहा धोकर पहुंचो। मन से रात्रि का स्नान स्वास्थ्य के लिए अच्छा नहीं होता। शरीर का स्नान न हो, मन का स्नान हो जाए। बिस्तर पर बैठो, भगवान का थोड़ा चिंतन करो और फिर सीधे लेट जाओ और अपने चित्त में न जाने कितनी कितनी वासनाएं हैं, कितने कितने दोष हैं, कितनी कितनी आपद आपी है, उन सब को मिटाने का एक सुंदर महामंत्र मिला है। मेरे को इस उम्र में मिला है, 68 साल की उम्र में, शास्त्रों से गजब का लाभ होगा। आप 12, 15, 25 साल से जो कुछ करते हैं और चित्त अभी मन वश नहीं हुआ, दुख मिटा नहीं, चिंता हटी नहीं, ये करने से दुख, पीड़ा, रोग और चिंता हटाना आपके पुरुषार्थ नहीं, वो परम सत्ता का हाथ आ जाएगा उसमें। जैसे बच्चा अपने बल से चले तो नपा तुला, लेकिन पिताजी की उंगली पकड़ लिया अथवा पिता ने हाथ पकड़ लिया तो सहज हो जाता है। ऐसे एक मंत्र है, उसमें 6 बीज मंत्र मिले हुए। रात को सोते समय वो मंत्र पढ़ते पढ़ते सो जाए, आपका चित्त के दोष, बुराइयां ऐसी भागेगी जैसे सूरज आने से निशाचर और अंधकार भगता है। मंत्र है ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराध्यामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ये 6 बीज मंत्र। ये मंत्र का अर्थ है कि सारे ब्रह्मांड को और सारे शरीरों को चलाने वाली चित्तात्मिका महाचित्ती शक्ति, चित्त स्वरूपिणी आत्मसत्ता मेरे चित्त के रोगों का शमन कर, शमन कर। ठम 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 स्वाहा, ठम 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 स्वाहा। ऐसा बोलते बोलते अगर सो जाते हो तो आपको 25-50 साल से भक्ति करने वाले दिखेंगे, उनसे आप अपने को आगे अनुभव कर लोगे। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराध्यामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराध्यामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराध्यामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराध्यामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि। चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम ठम ठम। ओम चित्तात्मिका महाचित्तिम चित्त स्वरूपिणी आराधयामि चित्तजान रोगान शमया शमया। ठम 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 स्वाहा, ठम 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 स्वाहा।